साङ्ख्यरूपमयायते गजाननाय पूर्णाय साङ्ख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुधारकायते अमेयाय च हेरम्ब परशुधारकायते मूषकवाहनायैव विश्वेशाय नमो नमः विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणी अनन्तविभवायैव परेषां पररूपिणी शिवपुत्राय देवाय गुहाग्रजाय ते नमः गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विष्णवादीनां विशेषेण कुलदेवाय ते नमः कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते ब्रह्मभूतप्रदायते
सिद्धिपते नाथ सिद्धिबुद्धिप्रदायिने सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः मोहदाय नमो नमः लम्बोदराय वै तुभ्यं सर्वोदरगताय च लम्बोदराय वै तुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नपा योगिनस्त्वां प्रजानन्ति तदाकारा भवन्ति ते तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्तवां गजानना तेन त्वं गजवक्त्रश्च किं स्तुमस्तवां गजानना वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपाः शङ्कराद्याश्च देवपाः शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः शुक्रादयश्च शेषाद्याः स्तोतुं शक्ता भवन्ति नः तथापि संस्तुतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना स्फूर्त्या त्वद्दर्शनात्मना एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः एवमुक्त्वा प्रणेमुस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन तोषितः भक्तिभावेन तोषितः
गजानन